श्रीगुरुभ्यो नमः। ईक्षत्यधिकरणं समाप्तं। तस्य अधिकरणस्य इदानीं स्वरूपम् अधिकरणशरीरं वक्तव्यं चेत् कथं वक्तव्यं? सदेव सौम्येदमग्र आसीत् इति वाक्यं छान्दोग्यवाक्यं विषयः। इदं वाक्यम् अचेतनप्रधानस्य जगत्कारणत्वं बोधयति वा उत परमात्मनः इति सन्देहः। अचेतनप्रधानस्यैव बोधयति इति पूर्वपक्षः, परमात्मनः इति सिद्धान्तः। आक्षेपसङ्गत्या अयं पूर्वपक्षः। आक्षेपसङ्गत्या पूर्वपक्षः इत्युक्ते यद्यपि समन्वयः प्रतिज्ञातः, जगत्कारणे ब्रह्मणि वेदान्तवाक्यानां समन्वयः प्रतिज्ञातः, परन्तु सः समन्वयो न युज्यते केषाञ्चित् वेदान्तवाक्यानां ब्रह्मभिन्ने अचेतनप्रधानादौ समन्वयदर्शनात् इति कृत्वा समन्वयो न युज्यते, समन्वयप्रतिज्ञा न घटते इत्येवम् आक्षेपसङ्गत्या पूर्वपक्षः। पूर्वाधिकरणस्य सिद्धान्तेन उत्तराधिकरणस्य पूर्वपक्षस्य यः सम्बन्धः सः अत्र सङ्गतिशब्देन उच्यते। अत्र सङ्गतिः इति प्रायेण तथैव विवक्षा अस्ति। कुत्रचित् वैलक्षण्यमपि भवति, परन्तु प्रायेण एवं वर्तते। पूर्वाधिकरणसिद्धान्तस्य उत्तराधिकरणपूर्वपक्षस्य च कथं सम्बन्धः इति। पूर्वाधिकरणे कः सिद्धान्तः आसीत् इत्युक्ते जगत्कारणे ब्रह्मणि वेदान्तवाक्यानि समनुगतार्थानि वर्तन्ते इति प्रतिज्ञापरं पूर्वसूत्रं। तत्र प्रतिज्ञां कर्तुमेव न शक्यते इति ये आक्षेपाः तत्र उद्भाविताः ते परिहृताः। सा प्रतिज्ञा तु कृता, प्रतिज्ञा तु स्थापिता, सा एव प्रतिज्ञा पुनः आक्षिप्ता स्थलविशेषप्रदर्शनेन। आक्षिप्य आक्षेपं निरस्य तस्यापि वाक्यस्य ब्रह्मपरत्वमेव इति समर्थनं कृतम् इति आक्षेपसङ्गत्या अधिकरणारम्भः इति वक्तव्यं। पूर्वपक्षे सिद्धान्ते च फलभेदो वक्तव्यः। पूर्वपक्षे फलं नाम पूर्वपक्षस्य खण्डनाभावे यत् सिद्ध्यति तत् पूर्वपक्षे फलम् इति। पूर्वपक्षस्तु अवश्यं निराकरणीयः। यदि न निराक्रियते तर्हि किं भवति? तदेव पूर्वपक्षस्य फलं। किं भवति इत्युक्ते अचेतनप्रधानपरत्वमपि कदाचित् केषाञ्चित् वाक्यानाम् अस्ति इति कृत्वा समन्वयप्रतिज्ञा न सिद्ध्यति इत्येव। समन्वयप्रतिज्ञा यदि न घटते तर्हि शास्त्रं न आरम्भणीयमित्येव भविष्यति। यतः आरम्भणीयमिति प्रतिज्ञाय समन्वयप्रतिज्ञा तस्यैव किं शेषभूता वर्तते। तर्हि जगत्कारणे ब्रह्मणि समन्वयः न प्रतिपादयितुं शक्यते इत्येव शास्त्रवैयर्थ्यमेव, शास्त्रारम्भवैयर्थ्यमेव अन्ततो गत्वा फलिष्यति इति पूर्वपक्षे फलं। सिद्धान्ते तु शास्त्रसार्थक्यं, शास्त्रारम्भसार्थक्यम् इति एवं फलभेदः वक्तुं शक्यते। इदानीम् अग्रिमम् अधिकरणम् आनन्दमयाधिकरणं। तत्र सामान्यतः आनन्दमयाधिकरणम् इति अत्र शीर्षकं दीयते, परन्तु इदं शीर्षकं किञ्चित् अग्रे दातव्यम् इति भाति। ग्रन्थेषु शीर्षकं तु अत्रैव दीयते, परन्तु इतः परं कश्चन भाष्यभागः अस्ति। अयं भाष्यभागः अग्रिमस्य ग्रन्थस्य, सामान्यतः अस्य सूत्रभाष्यग्रन्थस्य अग्रे किमर्थं प्रवृत्तिः इति सामान्यतः प्रदर्शनाय उपोद्घातरूपेण समग्रस्य इतः परस्य ग्रन्थभागस्य उपोद्घातरूपेण कश्चन भाष्यभागः अस्ति। तदनन्तरम् आनन्दमयाधिकरणम् इति वक्तव्यं। पश्यामः। जन्माद्यस्य यतः इत्यारभ्य श्रुतत्वाच्च इत्येवमन्तैः सूत्रैः यानि उदाहृतानि वेदान्तवाक्यानि तेषां वेदान्तवाक्यानां सर्वज्ञः सर्वशक्तिरीश्वरो जगतः जन्मस्थितिलयकारणम् इत्येतस्य अर्थस्य प्रतिपादकत्वं तेषां वाक्यानां न्यायपूर्वकं प्रतिपादितं किल।
जन्माद्यस्य यतः इत्यारभ्य श्रुतत्वाच्च इत्येवम् अन्तैः सूत्रैः इत्युक्ते ईक्षत्यधिकरणे अन्तिमसूत्रं श्रुतत्वाच्च इति तावत्पर्यन्तैः सूत्रैः यानि उदाहृतानि वेदान्तवाक्यानि तेषां वेदान्तवाक्यानां सर्वज्ञः सर्वशक्तिरीश्वरो जगतः जन्मस्थितिलयकारणम् इत्येतस्य अर्थस्य प्रतिपादकत्वं न विरुध्यते इति न्यायपूर्वकं प्रतिपादितम्। गतिसामान्योपन्यासेन च अत्रैव इतः पूर्वं गतिसामान्यात् इति प्रदर्शनेन गतिसामान्योपन्यासेन च सर्वे वेदान्ताश्चेतनकारणवादिनः इति व्याख्यातं। न तु इमान्येव वाक्यानि एवं विधानि इति न, अन्यान्यपि वाक्यानि एवं विधान्येव इति च व्याख्यातं। तर्हि सर्वं वक्तव्यं, सर्वम् उक्तमेव। समन्वयप्रतिज्ञा कृता, सा च क्वचित् प्रदर्शिता। अन्येषां वाक्यानां तर्हि का गतिः इत्युक्ते अन्येषां वाक्यानाम् इयमेव गतिः इत्यपि प्रदर्शितम्। अतः परस्य ग्रन्थस्य किमुत्थानमिति आक्षेपः। इतः परं ग्रन्थ एव किमर्थं वक्तव्यं सर्वं जातं किल इति चेत् उच्यते द्विरूपं हि ब्रह्म अवगम्यते नामरूपविकारभेदोपाधिविशिष्टं तद्विपरीतं च सर्वोपाधिविवर्जितं। ब्रह्म द्विरूपं ब्रह्म अवगम्यते, ब्रह्म द्विरूपम् अवगम्यते इति, ब्रह्मद्वयम् अवगम्यते इति न। द्विरूपं ब्रह्म एकमेव ब्रह्म द्वेधा वेदान्तवाक्येषु प्रतिपाद्यमानं दृश्यते। कथम् इत्युक्ते नामरूपविकारभेदोपाधिविशिष्टम् इत्युक्ते सोपाधिकम् इत्यर्थः। नामरूपात्मकविकारभेदाः विकारविशेषाः त एव उपाधयः, तादृश उपाधिभिर्विशिष्टं ब्रह्म अवगम्यते वेदान्तवाक्येषु। तद्विपरीतं च सर्वोपाधिविवर्जितं। कथम् इत्युक्ते वाक्यानि प्रदर्श्यन्ते। यत्र हि द्वैतमिव भवति इतरं पश्यति, यत्र त्वस्य सर्वमात्मैवाभूत् तत्केन कं पश्येदिति। अत्र अंशद्वयं। यत्र हि द्वैतमिव भवति इतरं पश्यति इत्येवं संसारावस्थायां उपाधिविशिष्टं स्वरूपं जीवस्यैव स्वरूपं तत्। इदानीम् इतरः जीवः इतरं पश्यति कदा संसारदशायाम् इत्यर्थः। संसारदशायां यः जगतः द्रष्टा इदम् उपहितं ब्रह्मैव खलु। संसारोपहितं ब्रह्मैव संसरति जीवभावेन इति स्थिते यत्र हि द्वैतमिव भवति इतरं पश्यति, यत्र त्वस्य सर्वमात्मैवाभूत् तत्केन कं पश्येत् इति मोक्षावस्थायां निरुपाधिकं स्वरूपम् आत्मनः प्रदर्श्यते। एवं यत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति स भूमा, अथ यत्रान्यत् पश्यत्यन्यत् शृणोत्यन्यत् विजानाति तदल्पम् इत्युक्ते यत्र इत्यनेन यस्मिन् ब्रह्मणि सोपाधिके ब्रह्मणि इत्यर्थः। अन्यत् पश्यति अन्यत् शृणोति अन्यत् विजानाति इत्युक्ते द्वैतसम्बन्धो वर्तते। आद्यपङ्क्तौ निरुपाधिकं यत्र निरुपाधिके ब्रह्मणि न अन्यत् पश्यति न अन्यत् शृणोति न अन्यत् विजानाति स भूमा। भूमा इत्यनेन निरुपाधिकं ब्रह्म अत्र उक्तम्। अथ यत्र सोपाधिके ब्रह्मणि अन्यत् पश्यति अन्यत् शृणोति अन्यत् विजानाति तदल्पं परिच्छिन्नम् इत्यर्थः। परिच्छिन्नं यो वै भूमा तदमृतम् अथ यदल्पं तन्मर्त्यं अल्पं तन्मर्त्यं विनाशि इति एकं स्थलम्। एवमेव सर्वाणि रूपाणि विचित्य धीरः नामानि कृत्वा अभिवदन् यदास्ते इदं सोपाधिकं रूपं। सोपाधिकं सर्वाणि रूपाणि विचित्य इत्युक्ते निर्माय। धीरः धीरशब्देन परमात्मा उच्यते। धीमान् धीरो नाम धीमान् इत्यर्थः। मत्वर्थीयः रप्रत्ययः। धीरः परमात्मा। नामानि कृत्वा अभिवदन् यदास्ते रूपाणि नामानि च कृत्वा नामरूपे विधाय इति। विधाय किं करोति अभिवदन् नाम व्यवहरन् इत्यर्थः। व्यवहरन् आस्ते जीवभावेन परमात्मा इव व्यवहरन् आस्ते इत्यपि सोपाधिकं रूपं प्रदर्शितम्।
निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम् अमृतस्य परं सेतुं दग्धेन्धनमिवानलं नेति नेति अस्थूलमननु न्यूनमन्यत् स्थानं सम्पूर्णमन्यत् इति च पश्यन्तु अत्र निष्कलं निष्क्रियं शान्तं निरवध्यं निरञ्जनम् इति निरुपाधिकब्रह्मपरं नेति नेति इति सर्वनामरूपप्रतिषेधेन निरुपाधिकब्रह्मपरम् अस्थूलमननु इति गुणनिषेधेन निरुपाधिकब्रह्मपरं न्यूनमन्यत् स्थानं सम्पूर्णमन्यत् इति विभागेन प्रदर्शनं ब्रह्मणः एकं स्थानं न्यूनम् इत्यनेन सोपाधिकं परिच्छिन्नत्वात् सोपाधिकं विवक्षितं सम्पूर्णमन्यत् इत्यनेन अपरिच्छिन्नं विवक्षितम् एवं सहस्रशः विद्याविद्याविषयभेदेन ब्रह्मणः द्विरूपतां दर्शयन्ति वाक्यानि रूपद्वयं ब्रह्मणः वेदान्तवाक्यानि प्रतिपादयन्ति विद्याविद्याविषयभेदेन विद्याविद्ययोर्वैलक्षण्यात् इत्युक्तं खलु गीताभाष्ये न तत्र 13 विद्याविद्ययोर् अन्यत्वेन उपपत्तेः इति विद्यादशां पुरस्कृत्य निर्गुणं स्वरूपम् उच्यते अविद्यादशां पुरस्कृत्य संसारदशां पुरस्कृत्य सोपाधिकं स्वरूपम् उच्यते इत्येवं विद्यावस्था एवं द्विरूपतां दर्शयन्ति वाक्यानि तत्र अविद्यावस्थायां ब्रह्मणः उपासकादिलक्षणः सर्वो व्यवहारः अविद्यावस्थायां ब्रह्मणः उपासकादिलक्षणः सर्वोपि व्यवहारः भवति तत्र कानिचित् ब्रह्मणः इत्युक्ते इदानीम् उपासनापराणि वाक्यानि इमानि इति वक्तव्यं यानि सोपाधिकं ब्रह्मस्वरूपं प्रतिपादयन्ति वाक्यानि तानि उपासनार्थानि इति वक्तव्यम् अन्यानि ज्ञेयब्रह्मस्वरूपप्रतिपादकानि इति वक्तव्यम् एतत् सर्वं यदि नोच्यते तर्हि परस्परविरोधेन वेदान्तानाम् अप्रामाण्यं किल भविष्यति तस्मात् तत्सर्वं वक्तव्यम् एतदर्थम् अग्रिमस्य ग्रन्थस्य आरम्भः इति तदर्थं द्विरूपं ब्रह्म अवगम्यते यद्यपि ब्रह्म जगत्कारणम् इति स्थितं तर्हि तावदेव ब्रह्मस्वरूपं सर्वत्र उच्यते वा तथा नास्ति नित्यशुद्धबुद्धमुक्तस्वभावम् उच्यते जगत्कारणत्वेन उच्यते उपास्यं ब्रह्म उच्यते एतत् सर्वम् उच्यते तर्हि कुत्र कीदृशं ब्रह्म प्रतिपाद्यते तेषां परस्परविरोधपरिहारः कथं सगुणत्वं निर्गुणत्वं च कथं घटते इत्यादिकं व्युत्पादनीयं स्थलानि प्रदर्शनीयानि तत्र सर्वत्र अविरोधेन समन्वयप्रतिपादनीयः किञ्चित् गुणविशेषं दृष्ट्वा वाक्यस्य अन्यत्र नयनं यत् क्रियते तस्य कृते उत्तरं वक्तव्यम् एतत् सर्वम् अग्रे कर्तव्यम् अवशिष्यते अतः अग्रिमस्य ग्रन्थस्य आरम्भः इत्येव इदानीम् उच्यमानं वर्तते क्रमेण आगच्छति भाष्ये एवञ्च गुणाः प्रतिपाद्यन्ते गुणानां तत्र संसारदशायां सर्वोपि व्यवहारो भवति उपासनानि भवन्ति तत्र कानिचित् ब्रह्मणः उपासनानि अभ्युदयार्थानि कानिचित् क्रममुक्त्यर्थानि कानिचित् कर्मसमृद्ध्यर्थानि उपासनानि बहुविधानि उपदिश्यन्ते ब्रह्मण एव उपासनानि पश्यन्तु अन्योपासनं त्यज्यताम् अन्योपासनान्यपि वर्तन्ते उपनिषत्सु तानि प्रसङ्गात् उक्तानि इति मन्यामहे ब्रह्मणः एव उपासनं यदस्ति तत् किमर्थम् उक्तं मोक्षार्थम् इति न क्रममुक्त्यर्थम् इत्यपि न सांसारिकफलप्राप्त्यर्थमपि ब्रह्मणः उपासनं बहुत्र प्रतिपादितं वर्तते एवञ्च ब्रह्मोपासनं चेत् साक्षात् सः मोक्षे एव अधिकारी इत्यादिकं नास्ति तत्र कानिचित् ब्रह्मणः उपासनानि अभ्युदयार्थानि अभ्युदयो नाम सांसारिकं फलम् अत्रापि क्रममुक्तिव्यतिरिक्तम् अभ्युदयः विवक्षितः क्रममुक्तिव्यतिरिक्तः अभ्युदयः अत्र विवक्षितः कुतः कानिचित् क्रममुक्त्यर्थानि इति अग्रे अस्ति किल कानिचित् क्रममुक्त्यर्थानि इत्यस्ति
क्रममुक्तिरपि वस्तुगत्या अभ्युदयः इति वक्तुं शक्यते। अभ्युदयः निःश्रेयसम्, एतद्वयमेव किल। निःश्रेयसं नाम मोक्षः। तदतिरिक्तं सर्वोपि पुरुषार्थः अभ्युदयः। मोक्षव्यतिरिक्तः सर्वोपि पुरुषार्थः अभ्युदयः इति वक्तुं शक्यते। तर्हि एकया रीत्या ब्रह्मलोकोपि अभ्युदयः इति वक्तुं शक्यते, परन्तु अत्र तथा न व्याख्यातुं शक्यते। यतः कानिचित् क्रममुक्त्यर्थानि इति तत् पृथक् गृहीतं भाष्यकारैः इति कृत्वा अत्र अभ्युदयशब्देन ऐहिकमित्येव न स्वर्गादयोपि गृह्यन्ताम्, स्वर्गोऽपि गृह्यताम्, तावत्पर्यन्तम् अभ्युदयः इति अत्र वक्तव्यं। तत्र कानिचित् ब्रह्मणः उपासनानि अभ्युदयार्थानि प्रायेण प्रतीकोपासनानि, प्रायेण ब्रह्मणः प्रतीकोपासनानि प्रायेण अभ्युदयार्थानि इति स्वर्गादिफलार्थानि वर्तन्ते। एवं कानिचित् क्रममुक्त्यर्थानि शाण्डिल्यविद्या, दहरविद्या इत्यादयः अनेकाः इत्याद्याः विद्याः उपासनानि विहितानि वर्तन्ते। सम्पदुपासनानि तानि ब्रह्मणः उपासनानि चेत् नूनं क्रममुक्त्यर्थानि भवन्ति। क्रममुक्त्यर्थानि अनन्तरं कानिचित् कर्मसमृद्ध्यर्थानि। कर्मसमृद्ध्यर्थानि इत्युक्ते प्रायेण उपासनानि कर्मसमृद्ध्यर्थानि भवन्ति। कर्माङ्गावबद्धोपासनम् इति कश्चित् प्रकारः। कर्मणः इत्युक्ते वैदिकानां कर्मणाम् अङ्गं किञ्चित् आश्रित्य तस्य इदम् अङ्गम् एवमस्ति तदेवं चिन्तनीयम् इत्यादिरूपेण उपासनानि विधीयन्ते। कर्मणः यदङ्गं सामादिकं स्तोत्रादिकं तत्सम्बन्धी किञ्चित् चिन्तनविशेषः, तत्कालीनः स्वल्पकालमात्रव्यापि चिन्तनविशेषः। तत् मध्ये कियान् कालः तस्य याज्ञिकस्य लभ्यते, अध्वर्योः तावदेव लभ्यते, तावत्पर्यन्तं तत् कर्तव्यं। किञ्चित् चिन्तनम् अध्वर्युणा कर्तव्यं। तेन यजमानस्य फलं भवति। यजमानस्य फलं भवति नाम फलान्तरं न, तस्यैव कर्मणः यत् फलं तत्र समृद्धिर्भवति इति। अभ्युदयशिरस्कत्वम् इति मीमांसकाः वदन्ति तद्वत् तस्यैव कर्मणः फले कश्चित् अतिशयो भवति। षोडशिग्रहणे कृते तत्रैव अतिशयो भवति इति उच्यते। तद्वत् फलान्तरं प्रतिपादयितुं न शक्यते। एवं रीत्या इदानीं कर्मसमृद्ध्यर्थानि, तत् केवलं श्रौतं कर्म इत्येव न, कर्मसमृद्ध्यर्थानि स्वतन्त्राण्यपि कर्माणि भवन्ति। कर्माङ्गावबद्धोपासनान्येव न, जयादिहोमाः इत्यादयः तत्र प्रकृतस्यैव किञ्चित् उत्कर्षार्थम् एवं क्रियमाणानि कर्माणि कर्मसमृद्ध्यर्थानि। तत्र तादृशहोमाः अत्र न गृह्यन्ते। किमर्थं नाम ब्रह्मोपासनविषये विचारः। इदानीं ब्रह्मण एव उपासनविशेषः तत्र कर्मसमृद्ध्यर्थः। आम्, ब्रह्मोपासनं खलु, तर्हि मोक्षार्थमिति न मन्तव्यं। ब्रह्मोपासनं चेत् सर्वं मोक्षार्थमिति न। अग्रे भाष्यकाराः एव वक्ष्यन्ति, न हि ईयते फलाय ब्रह्म नोपास्यम् इति राजाज्ञा वर्तते इति। ईयते फलाय नाम ईयते एतादृशक्षुद्रफलाय स्वल्पफलाय ब्रह्मणः उपासनं विधातुं शक्यते वा इति न प्रष्टव्यं। स्वल्पफलायापि ब्रह्मणः उपासनं विधातुं शक्यते इति। महाफलाय ब्रह्मणः उपासनं चेत् तत् महाफलाय एव भवति। अत्र तु क्षुद्रं किमपि स्वल्पं फलं श्रूयते, तस्मात् अत्र उपास्यं ब्रह्म न इति एकत्र पूर्वपक्षः कृतः। तस्य समाधानग्रन्थे भाष्यकारैरुक्तम् एवं कोऽपि नियमो नास्ति। स्वल्पफलायापि ब्रह्मणः उपासनं सम्भवति, न सम्भवति इति न इति उक्तं, तदेव उच्यते। तर्हि एतत् सर्वं वर्तते, तत्र तत्र वाक्येषु वर्तते, तर्हि तद् विवेचनीयम् इति आशयः। तेषां गुणविशेषोपाधिभेदेन भेदः प्रसङ्गादुक्तमिदं। यदि इमानि सर्वाणि ब्रह्मोपासनानि तर्हि उपास्यन्तु ब्रह्मैव किल। तर्हि उपास्यस्य एकत्वात् उपासनायाः भेदः इति कथम्? एकमेव इदं सर्वम् उपासनं, ब्रह्मणः उपासनं। तर्हि बहुविधानि उपासनानि इति कथं भवता उच्यते इति शङ्कायाः उत्तरं प्रसङ्गात् दीयते। तथा न, उपास्यस्य ब्रह्मणः एकत्वेपि उपासनं भिद्यते।
कुतः उपासनभेदस्तु उपास्य गुणविशेषभेदेन उपास्यं ब्रह्म परन्तु एकमेव ब्रह्म अनेकधा उपास्यते खलु यथा अद्यत्वेपि अस्माभिः एकस्यैव परमात्मनः अनेकधा मूर्तिभेदं प्रकल्प्य आराधनं क्रियमाणमस्ति तत्र का गतिः तदेकं सर्वम् एकमेव उपासनम् इति उच्यते चेत् एकस्याः देवतायाः पूजा कृता चेत् अन्यस्याः देवतायाः न कर्तव्या एक एव खलु परमात्मा एकस्यैव परमात्मनः शिव इति रूपं विष्णुरिति रूपं तर्हि शिवपूजा जाता इतः परं विष्णुपूजा मास्तु इति नास्ति यत्र शिवपूजा विष्णुपूजा च समुचित्य अनुष्ठेया वर्तते तत्र शिवश्च परमात्मा विष्णुश्च परमात्मा एक एव सः इति न पृथक् अनुष्ठानं नापेक्षते इति कश्चित् शिष्टः वदति वा तथा नास्ति कुतः उपास्यस्य एकत्वेपि उपासन स्वरूपवैलक्षण्यं वर्तते गुणभेदेन स्वरूपवैलक्षण्यं वर्तते इति कृत्वा अनुष्ठानवैलक्षण्यं वर्तते अङ्गवैलक्षण्यं वर्तते सर्वं वैलक्षण्येन सम्पादितं यथा पूजादिष्वपि सम्पादितं अन्यत्रापि सम्पादितं तद् उपासनेपि सम्पादितं केवलं चित्तवृत्तिविशेषरूपे इत्यपि तदेव उपास्यस्य वस्तुतः एकत्वेपि औपाधिकगुणभेदेन औपाधिकश्च भेदः इष्यते परमात्मनोपि औपाधिकश्च भेदः इष्यते गुणविशेषोपाधिभेदेन तेषां भेदः तेषाम् उपासनानां भेदः गुणविशेषोपाधिभेदेन उपास्यस्य भेदः इति कृत्वा उपासनायाः भेदः उपास्यस्यापि भेदो वर्तते औपाधिकभेदस्तु वर्तते परमात्मनः अपि औपाधिकभेदकल्पने को विरोधः अतः उपासनानि भिद्यन्ते जातं खलु एक एव तु परमात्मा ईश्वरः तैस्तैर्गुणैर्विशिष्टः उपास्यो यद्यपि भवति उपास्यः एक एव परमात्मा यद्यपि भवति तथापि यथा गुणोपासनमेव फलानि भिद्यन्ते फलानि च भिद्यन्ते फलं च भिद्यते गुणभेदेन एवं किल फलानि च भिद्यन्ते यथा यथोपासते तदेव भवति इति श्रुतेः यथा यथा उपासते येन प्रकारेण उपासते तं प्रकारं सः प्राप्नोति इति तर्हि एतत् फलविशिष्टरूपेण यदा एतत् फलजनकत्वविशिष्टरूपेण यदा उपास्यते तत् फलजनको सः भवति सः एतत् फलजनकत्वविशिष्टरूपेण यदा सः उपास्यते तदा तत्फलजनको भवति अत एव उपासनायां विशेषाः उक्ताः एतत् फलजनकत्वेन यदि उपास्यते तर्हि एतादृशरूपेण उपासनीयं तत्फलजनकत्वविशिष्टरूपेण चेत् तथा उपासनीयम् इत्यादि उपासनाशास्त्रं बहुधा प्रपञ्चितं वर्तते इति श्रुतेः यथा क्रतुरस्मिन् लोके पुरुषो भवति तथेतप्रेत्य भवति इति च छान्दोग्ये तत्क्रतुन्यायः इत्युच्यते इदं तु अग्रे आगमिष्यति तदानीं निरूपयिष्यामि एवं यं ये यथा मां प्रपद्यन्ते तांस्तथैव भजाम्यहं तथैव अनुगृह्णामि इत्यर्थः इति अस्ति गीतायाम् अस्ति यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेव इति कौन्तेय सदा तद्भावभावितः इति यद्यप्येक एव आत्मा सर्वभूतेषु स्थावरजङ्गमेषु गूढः तथापि चित्तोपाधिविशेषतारतम्याद् आत्मनः कूटस्थनित्यस्य एकरूपस्यापि उत्तरोत्तरम् आविष्कृतस्य तारतम्यम् ऐश्वर्यशक्तिविशेषैः श्रूयते तस्य च आत्मानम् आविस्तरां वेद इत्यत्र इदमपि पश्यतु एक एव आत्मा आत्मन्यपि औपाधिकभेदः श्रूयते परमात्मा एकम् इदानीं जीवात्मपक्षे पश्यामः तत्रापि आत्मा सर्वभूतेषु स्थावरजङ्गमेषु गूढः एक एव आत्मा जीवात्मभावेन ब्रह्मणः यत्स्वरूपं परमात्मभावेन ब्रह्मणः यत्स्वरूपम् एतद्वयं स्वीक्रियताम् शुद्धस्य चैतन्यस्य ईश्वरकोटौ निक्षेप्तव्यानि कानिचित् रूपाणि
तत्रापि औपाधिकभेदाः बहवः सन्ति उपासनार्थम् उपदिष्टाः। इतः परं जीवकोटौ निक्षेप्तव्यानि रूपाणि तत्रापि औपाधिकभेदास्तु अवश्यं कल्पनीयाः अस्माकं प्रत्यक्षसिद्धत्वात्। इतरविलक्षणतया स्वस्वरूपं विलक्षणं दृश्यते इति कृत्वा तत्र आत्मनि सर्वभूतेषु स्थावरजङ्गमेषु गूढः एक एव आत्मा एकमेव चैतन्यं तथापि चित्तोपाधिविशेषतारतम्यात् आत्मनः कूटस्थनित्यस्य एकरूपस्यापि उत्तरोत्तरम् आविष्कृतस्य तारतम्यम् इत्युक्ते चित्तवैलक्षण्येन चित्तस्य वैलक्षण्येन जीवे तारतम्यं भवति, जीवस्य संस्कारे तारतम्यं भवति, सामर्थ्ये तारतम्यं भवति, सर्वत्र तारतम्यं भविष्यति इति उत्तरोत्तरम् आविष्कृतस्य तारतम्य ऐश्वर्यशक्तिविशेषैः तारतम्येन ऐश्वर्यशक्तिविशेषेण च विशेषैश्च श्रूयते। तस्य यः आत्मानम् आविस्तरां वेद इति आविस्तराम् आत्मानं वेद इत्युक्ते तथा वैचित्र्यम् आत्मनि अनुभूयते प्राणिनाम् आत्मसु यद्यपि एक एव आत्मा ऐश्वर्यशक्तिविशेषाः भिन्नाः इति अनुभूयन्ते। कथम् इत्युक्ते औपाधिकभेदेन इत्यत्र स्मृतावपि यद्यद् विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं मम तेजोंशसम्भवम् इति आत्मनि जीवात्मस्व एव यद्यद् विभूतिमत्सत्त्वम् एकस्य विभूतयः अधिकाः अन्यस्य तावत्यः विभूतयो न सन्ति इत्येवं विभूतिमत्सत्त्वं श्रीमदूर्जितमेव वा तत्तदेवावगच्छत्वं यावत् विभूतिविशेषः तत्सर्वं भगवत एव आविष्कारः इति अवगन्तव्यम् इति भगवदुपदेशः श्रूयते। आविर्भाव अभिव्यक्तिविशेषः सर्वोपि महिमा भगवत एव जीवात्मसु दृश्यमानः अपि भगवत एव आविष्कारविशेषः इति मत्वा अस्माभिः सादरैर्भवितव्यम् इति यत्र यत्र विभूत्याद्यतिशयः स ईश्वरः इत्युपास्यतया चोद्यते। अत्र गीतायाम् अत्र ईश्वरभावः द्रष्टव्यः इति विभूत्यतिशयः यदा प्राणिष्वपि दृश्यते तत्र ईश्वरभावेन चिन्तनं कर्तव्यमिति उपासनं विधीयते इति गीतायाम् इत्युपास्यतया चोद्यते तत्र इष्यते तथा। एवम् इहापि आदित्यमण्डले हिरण्मयपुरुषः सर्वपाप्मोदयलिङ्गात् पर एव इति वक्ष्यति। इहापि आदित्यमण्डले हिरण्मयः पुरुषः सर्वपाप्मोदयलिङ्गात् पर एव इति वक्ष्यति। अत्रापि अग्रे अधिकरणे हिरण्मयपुरुषः आदित्यमण्डले आदित्ये तिष्ठन् किमस्ति अग्रे अन्तस्तद्धर्मोपदेशादित्यधिकरणम् आगमिष्यति। तत्र हिरण्यश्मश्रुः हिरण्यकेशः आप्रणखात् सर्व एव सुवर्णः इत्यादि तस्य यथा कप्यासं पुण्डरीकमेव मक्षिणी इति वाक्यं विषयीकृत्य अधिकरणं प्रवर्तते। तत्र आदित्यमण्डले हिरण्मयपुरुषः कश्चन श्रूयते सः परमात्मा इति वक्ष्यति। एवम् आकाशस्तल्लिङ्गात् इत्यादिषु द्रष्टव्यम्। एवं रीत्या इदं किमर्थम् उक्तम् इदानीम् अन्ततो गत्वा किं जातम् औपाधिकभेदभिन्नानि जैवान्यपि रूपाणि दृश्यन्ते ऐश्वराण्यपि रूपाणि दृश्यन्ते एतादृश सर्व उपाधिवर्जितमपि रूपं दृश्यते सर्वमपि एकस्यैव चैतन्यस्य परमात्मनः स्वरूपम् इति स्थिते कथम् उपनिषद्वाक्येभ्यः परमात्मा अविरोधेन प्रत्येतव्यः इत्येतत् सम्यक् निरूपणीयमस्ति। तदर्थं युक्तयः विचारणीयाः। कथं परमात्मपरत्वं निर्धारणीयं? गुणाः परमात्मना इत्येव नास्ति किल। तर्हि परमात्मभिन्नः कश्चित् पदार्थः अनेकैर्गुणैः अत्र उपदिष्टो वा अथवा औपाधिकगुणैः परमात्मैव उपास्यत्वेन उपदिष्टो वा इति द्रष्टव्यम्। उपनिषत्सु परमात्मा एव सर्वेषु वाक्येषु प्रतिपाद्यते इत्यस्ति वा? तथा नास्ति। उपनिषद्वाक्यं चेत् सर्वं वाक्यं परमात्मानमेव वदति, परमात्मपर एव सर्वस्य वाक्यस्य अर्थः इति तथा नास्ति किल। अवान्तरवाक्यानि मध्ये मध्ये भवन्ति इति स्थिते सर्वत्र परमात्मा एव उच्यते इति वक्तुं न शक्यते। तर्हि गुणाः श्रूयन्ते इति कृत्वा परमात्मा न इत्यपि वक्तुं न शक्यते।
कदाचित् गुणविशेषविशिष्टः अन्य एव पदार्थः उपास्यत्वेन उपदिष्टः स्यात्, कदाचित् गुणविशेषविशिष्टः परमात्मा एव उपदिष्टः स्यात्, तर्हि विवेचनीयमस्ति। एतदर्थम् अग्रे विचारः कर्तव्यः। एवं सद्योमुक्तिकारणमपि आत्मज्ञानम् उपाधिविशेषद्वारेण उपदिश्यमानमपि अविवक्षितोपाधिसम्बन्धविशेषं परापरविषयत्वेन सन्दिह्यमानं वाक्यगतिपर्यालोचनया निर्णेतव्यं भवति इति। इदं किमस्ति, सगुणोपासनप्रकरणे पश्यन्तु, सगुणोपासनस्य प्रकरणं चेत् तत्र उपाधिसम्बन्धो विवक्षितः। निर्गुणप्रकरणम् इत्यस्ति, तत्रापि कदाचित् उपाधिसम्बन्धविशेषेण परमात्मनः कीर्तनं भवति। तत् किमर्थम् इति पृष्टे तद् निरूपणीयं किल। निर्गुणप्रकरणे उपाधिसम्बन्धः किमर्थं श्रूयते इत्युक्ते तत्र बोधनप्रक्रियाम् आश्रित्य श्रुतिः कदाचित् प्रतियोगित्वेन निषेधव्यत्वेन रूपेण तान् गुणान् उपस्थापयति, अथवा लोकसिद्धम् अनूद्य एवं रीत्या एतत् सर्वं भवति। तदेव उच्यते सद्योमुक्तिकारणमपि आत्मज्ञानम् उपाधिविशेषद्वारेण उपदिश्यमानमपि। पश्यतु, आत्मज्ञानं सद्योमुक्तिकारणम्, आत्मज्ञानमात्रेण मुक्तिः, इतः परम् अन्यस्य अपेक्षा नास्ति। तर्हि मुक्त्यनन्तरं यदि किञ्चित् उपासनम् अपेक्षितं स्यात् तर्हि निर्गुणप्रकरणे इदं सद्योमुक्तिकारणमपि इति लिखितं खलु। किमर्थम् इत्युक्ते कश्चिदेवं वदेत्, निर्गुणप्रकरणे किमर्थं सगुणस्य परमेश्वरस्य कीर्तनम् इत्युक्ते निर्गुणब्रह्मज्ञानं साक्षात् मोक्षकारणं न भवति, निर्गुणब्रह्मज्ञानात् परमपि किञ्चित् सगुणं रूपं चिन्तनीयं स्यात्, तदर्थं स्यात् इति। तथा न इति, तदर्थम् उच्यते सद्योमुक्तिकारणम् आत्मज्ञानम्। आत्मज्ञानं सद्योमुक्तिकारणं वर्तते, ततः परं निर्गुण तत्र सगुणविद्यायाः प्रसक्तिर्नास्ति, तस्मात् तदर्थमिति वक्तुं न शक्यते। तर्हि सद्योमुक्तिकारणत्वादेव आत्मज्ञानस्य तादृशनिर्गुणप्रकरणे उपाधिसम्बन्धः यदि श्रूयते, श्रूयमाणमपि तत् उपाधिसम्बन्धं परित्यज्यैव आत्मस्वरूपं ततः अवगन्तव्यम् इति बोधनीयमस्ति इति। सद्योमुक्तिकारणमप्यात्मज्ञानम् उपाधिविशेषद्वारेण उपदिश्यमानमपि, उपाधिविशेषद्वारेण निर्गुणस्यापि उपदेशः सम्भवति। उपदेशस्तु निर्गुणस्यैव, परन्तु सगुणोपदेशवत् भवति कुत्रचित्। एवम् अग्रे स्थलानि द्रष्टुं शक्यन्ते इति। उपदिश्यमानमपि परन्तु अविवक्षितोपाधिसम्बन्धविशेषं परापरविषयत्वेन सन्दिह्यमानम् अविवक्षितोपाधिसम्बन्धविशेषः विशेषं तत्र ग्राह्यं वर्तते। उपासनार्थम् उपदिष्टं चेत् उपाधिसम्बन्धो विवक्षितः, उपाधिसम्बन्धं विना उपासनं कर्तुं न शक्यते। यत्र उपासनार्थम् उपदेशः तत्र उपाधिसम्बन्धस्य अविवक्षा नास्ति, विवक्षा वर्तते। यत्र तु न शक्यते, उपाधिसम्बन्धं विना उपासनं कर्तुं न शक्यते। निर्गुणस्य तु निर्गुणत्वमेव कश्चन उपाधिः। उपासनम् इत्युक्ते निर्गुणस्य उपासनं नाम उपासनम् इति शब्देन भवता उच्यते चेत् तत्र कश्चित् धर्मः अवश्यं कल्पनीयः एव। तद् निर्गुणत्वमेव धर्मः इति कश्चित् कल्पयेत् तावदेव। अत एव निर्गुणत्वम् इति धर्मः इति न, निर्गुणत्वं धर्मः इत्युक्ते निर्गुणत्वेन चिन्तनम् इति, निर्गुणत्वमेव धर्मः इति चिन्तनं न, तदा अबद्धं भवति। निर्गुणोपासनं नाम निर्गुणत्वेन चिन्तनं, धर्मिणः चिन्तनं, निर्गुणत्वप्रकारकधर्मविशेषिकवृत्तिः ब्रह्मविशेषिकवृत्तिः भवति। तावदेव मम विवक्षितं। निर्गुणं निर्गुणत्ववत् इति चिन्तनम् इति न, तथा न। निर्गुणत्वं तत्र भासते, तावन्मात्रेण उपासनम् इति भवति। अस्तु तत्रापि तथाविधचिन्तनस्थलेपि उपाधेः सम्बन्धविवक्षा नास्ति इति भवतु, भवदुक्तरीत्या सम्यगेव। अस्तु, एवञ्च तत्र उपाधिविशेषसम्बन्धं परित्यज्य तत्स्वरूपम् अवगन्तव्यम्
तत्र तर्हि परब्रह्मविवक्षितं वा अथवा अपरब्रह्मविवक्षितं वा इति सन्दिह्यमानं स्थलं भवति इति कृत्वा वाक्यगतिपर्यालोचनया, वाक्यगतिः इत्युक्ते तात्पर्यपर्यालोचनया तत्सर्वं निर्णेतव्यं भवति। यथा इहैव तावत् आनन्दमयोऽभ्यासादिति एवं तत्र नीत्वा स्थापितम्। अग्रिमे अधिकरणे अत्रैव अनुपदं चिन्त्यमानं प्रकरणं किञ्चिदस्ति। तत्र किम् उपास्यं ब्रह्म उपदिश्यते वा परं ब्रह्म उपदिश्यते वा तदपि कस्मिन् वाक्ये उपदिश्यते इत्यादि सर्वं चिन्तनीयं भविष्यति। तैत्तिरीयकं पञ्चकोश प्रकरणम् आदाय एवम् एकमपि ब्रह्म अपेक्षितोपाधिसम्बन्धं निरस्तोपाधिसम्बन्धं च उपास्यत्वेन ज्ञेयत्वेन च वेदान्तेषु उपदिश्यते इति प्रदर्शयितुं परो ग्रन्थः आरभ्यते। अपेक्षितोपाधिसम्बन्धम् उपासनार्थं, निरस्तोपाधिसम्बन्धं ज्ञानार्थम्, उपास्यत्वेन ज्ञेयत्वेन वेदान्तेषु उपदिश्यमानं वेदान्तेषु उपदिश्यते इति प्रदर्शयितुं परो ग्रन्थः आरभ्यते। एवञ्च सर्वेषां एतादृशानां वेदान्तवाक्यानां समन्वयो नाम अविरोधेन गतिचिन्तनम्। इदं तु तत्तद्वाक्यान्यादाय विशिष्य विचार्यते चेदेव लभ्यते। यतः वाक्यस्य समन्वयप्रदर्शितः, समन्वयप्रतिज्ञातः आदौ सर्वेषां वेदान्तवाक्यानां समन्वयो भवति इति प्रतिज्ञातम्, एकत्र समन्वयः प्रदर्शितः इत्येतावन्मात्रेण समन्वयप्रतिज्ञायाः किं भवति, निर्वाहो न जायते। गतिसामान्यप्रदर्शनं च कृतम्। अंशद्वयम् अस्ति भोः इदानीं, गतिसामान्याच्च इत्युक्तम् ईक्षत्यधिकरणे सूत्रं। तत्र किमुक्तं, जगत्कारणत्वविषये एकरूपता वेदान्तवाक्येषु वर्तते। जगत्कारणं किम् इत्यत्र वेदान्तवाक्यानां सर्वेषामपि समानं मतं वर्तते। सर्वेषु वेदान्तवाक्येषु समाना अवगतिरस्ति इति एका प्रतिज्ञा मध्ये कृता। सापि प्रतिज्ञा एव जाता, तदुपपादनीयं किल। तदुपपादनाय कानिचित् अधिकरणानि आगमिष्यन्ति। ततः पूर्वं समन्वयप्रतिज्ञा कृता वर्तते। सर्वाणि वेदान्तवाक्यानि, सर्वाणि इत्युक्ते सर्वाणि ब्रह्मपरत्वेन सन्दिह्यमानानि, ब्रह्मपरत्वेन निर्णेतव्यानि, ब्रह्मपरं वा अब्रह्मपरं वा इति सन्दिह्यमानानि, वस्तुतो ब्रह्मपराणि, ब्रह्मपरत्वेन निर्णेतव्यानि यानि वाक्यानि कथं ब्रह्मपरत्वेन निर्णेतुं शक्यानि यावता पूर्वपक्षिणां शङ्काः न निराक्रियन्ते, परस्परविरोधो न परिह्रियते इति स्थिते तत् तात्पर्यलिङ्गानि उक्त्वा तानि स्थलानि शोधनीयानि वर्तन्ते इत्येतदर्थम् इतः परस्य ग्रन्थे बहूनाम् अधिकरणानां प्रवृत्तिः। मध्ये केषाञ्चित् अधिकरणानां प्रवृत्तिस्तु किमर्थम् इत्युक्ते गतिसामान्यं प्रतिज्ञा अपि कृता वर्तते। गतिसामान्यप्रतिज्ञा नाम का? जगत्कारणत्वं, चेतनस्यैव जगत्कारणत्ववादिन्यः सर्वापि श्रुतयो वर्तन्ते। तत्प्रदर्शनाय अपि कानिचित् अधिकरणानि वर्तन्ते। एतद्वयमेव कृत्यम्। एवञ्च प्रतिज्ञाद्वयम् एतावता प्राप्तमस्ति। सा प्रतिज्ञा एव जाता, सा सर्वत्र योजनीया। एकत्र तु योजनं जातं तावता न सम्भवति। अविरोधः सम्पादनीयश्चेत् सर्वाणि वाक्यानि परिशीलनीयानि। तदर्थम् अपेक्षितानां युक्तीनाम् अनुसन्धानं कर्तव्यमस्ति, तद्व्युत्पादनीयमस्ति। सर्वाणि वाक्यानि इदानीम् अस्मिन् ग्रन्थे संशोध्यन्ते इति न, मया आरम्भे उक्तरीत्या सर्वेषां वाक्यानां संशोधनाय अपेक्षिताः न्यायाः व्युत्पाद्यन्ते। ते न्यायाः व्युत्पादिताश्चेत् आचार्याः ततः परं निवर्तन्ते। समन्वयाध्यायः इति, समन्वयाध्याये ते न्यायाः व्युत्पादनीयाः इति एतदर्थम् अग्रिमो ग्रन्थः आरभ्यते इत्येव। सर्वेषां वेदान्तवाक्यानां ब्रह्मपरत्वमेव महावाक्यानामेव तद् परम्परया भवति। तत्तु भवति तदन्यत्। सर्वेषां वेदान्तवाक्यानां ब्रह्मणि तात्पर्यम् इति तु तदन्यत्। इदानीं तथा सर्वेषाम् इति अत्र विवक्षा नास्ति। अत्र विचार्यं त्वं किं कस्य इत्युक्ते ब्रह्मपरत्वेन सन्दिह्यमानानां वस्तुतो ब्रह्मपराणां ब्रह्मपरत्वेन सन्दिह्यमानानां
वाक्यानामेव निर्णयाय यानि वाक्यानि प्रसङ्गादागतानि अब्रह्मोपासनविधायकानि किञ्चित् प्रसङ्गात् अन्यत् किञ्चित् वक्तुम् आगतानि वाक्यानि तेषां प्रसङ्गागतत्वादेव तत्र विरोधित्वं नास्ति, तत्र क्लेशो नास्ति, ज्ञायते खलु। कदाचित् कर्मकाण्डे वक्तव्यं किञ्चित् तस्य शेषः अत्र उच्यते, तदपि भवति किञ्चित् भवति मध्ये, तत् प्रसङ्गादागतं। प्रसङ्गादागतं किञ्चित् उपनिषदि प्रकरणविरोधि न भवति। उपनिषदि मया उच्यते, उपनिषदि प्रसङ्गादागतं एवं भवति किल मध्ये ऐहिकफलाय किञ्चित् उच्यते मध्ये, तदपि भवति। अब्रह्मोपासनमपि उच्यते, अन्यदपि किञ्चित् तत्त्वं मध्ये व्युत्पाद्यते, सर्वं प्रसङ्गादागतं। तत् त्यज्यतां तावदेव। तत्र प्रसङ्गादागतत्वादेव तत् तात्पर्यविरोधि नास्ति। तत्र सर्वेषां वेदान्तवाक्यानां ब्रह्मणि समन्वयः इत्यस्य विरोधि नास्ति। परन्तु ब्रह्मपरत्वेन वस्तुतो निरूपणीयानां वाक्यानां ब्रह्मपरत्वसन्देहे पूर्वपक्षे अनिराक्रियमाणे समन्वयविरोधस्तु भवत्येव। अतः वक्ष्यमाणानां सर्वेषाम् अधिकरणानां किम् अध्यायसङ्गतिः का इत्युक्ते समन्वयः, ब्रह्मणि समन्वयः इत्येव। इत्युक्ते अधिकरणेषु सर्वत्र समन्वयाध्याये अधिकरणे ब्रह्मपरं वा तद्भिन्नपरं वा इत्येव पूर्वपक्षः। मीमांसायाम् इव अत्र तथा नास्ति। मीमांसायां तु भिन्नविचाराः भवन्ति। अत्र तानि प्रकरणानि भिन्नानि प्रकरणानि स्वीकृत्य विचाराः क्रियन्ते। अत्र तु तादृशं वैचित्र्यं नास्ति। अत्र समन्वयाध्याये किञ्चित् वाक्यम् उदाह्रियते, इदं ब्रह्मपरं वा तद्भिन्नपरं वा इत्येव सन्देहः। सर्वत्र स एव सन्देहः, ब्रह्मपरं वा तद्भिन्नपरं वा। ब्रह्मपरम् इत्येव सिद्धान्तः, तद्भिन्नपरम् इत्येव पूर्वपक्षः। इदं सर्वं क्लुप्तम्। अत्र किमपि नूतनं न प्रतीक्षणीयं, परन्तु विचारे वैचित्र्यं भवति। विचारक्रमे एव वैचित्र्यं, न तु पूर्वपक्षे सिद्धान्ते वा किमपि अस्माभिः अचिन्तितं नूतनं किमपि लभ्यते इति न मन्तव्यं। ब्रह्मपरं न इति पूर्वपक्षः, ब्रह्मपरम् इति सिद्धान्तः। एवमेव सर्वत्र अधिकरणेषु समन्वयाध्याये एवमेव द्रष्टव्यं। यतः तदर्थमेव आगतं किल। अतः समन्वयप्रतिज्ञा वर्तते, तां प्रतिज्ञां परिपालयितुं किल आगतं, तस्मात् तथैव भवति। एवम् एकमपि ब्रह्म अपेक्षितोपाधिसम्बन्धं निरस्तोपाधिसम्बन्धं च उपास्यत्वेन ज्ञेयत्वेन च वेदान्तेषु उपदिश्यते इति प्रदर्शयितुं परो ग्रन्थः आरभ्यते। यच्च गतिसामान्यादित्यचेतनकारणनिराकरणमुक्तं तदपि वाक्यान्तराणि ब्रह्मविषयाणि व्याचक्षाणेन ब्रह्मविपरीतकारणनिषेधेन प्रपञ्चते। अवगतं किल। अन्ततो गत्वा अस्य उपोद्घातभाष्यस्य तात्पर्यं किम् इत्युक्ते इदं प्रतिज्ञाद्वयं कृतमस्ति इदानीं, तद् व्यवस्थापनीयम्। एकं तु समन्वयप्रतिज्ञा, अन्या च कारणत्वप्रतिज्ञा। चेतनकारणत्वप्रतिज्ञा, जगतः चेतनकारणकत्वम् एकं प्रतिज्ञातं, तस्याः प्रतिज्ञायाः भङ्गो नास्ति इति समर्थनीयं। वेदान्तवाक्यानां ब्रह्मप्रतिपादकत्वेन सन्दिह्यमानानां ब्रह्मप्रतिपादकत्वं व्युत्पादनीयम्। एतदर्थं न्यायाः चिन्तनीयाः इति, तदर्थम् इत्येव परो ग्रन्थः आरभ्यते इति। अत्र अद्य समापयामः। यतः आनन्दमयोऽभ्यासादिति सः विचारः इदानीम् आरभ्यते चेत् अग्रे न मध्ये त्यक्तव्यं स्यात्। श्वः पश्यामः। ओम्।